दर्शकों, पितृपक्ष का समय चल रहा है और हम सभी अपने पितरों को प्रसन्न करके उनसे आशीर्वाद पाने की कामना रखते हैं। इसी क्रम में आज हम आपको गरुड़ पुराण में वर्णित कुलामृत स्तोत्र का पाठ बताने जा रहे हैं, जिसका पाठ करने से पितृदेव प्रसन्न होकर आपको अवश्य ही आशीर्वाद देते हैं। और साथ ही साथ जो मनुष्य प्रयत्न पूर्वक नित्य इस स्तुति का पाठ करता है, उसके करोड़ों जन्मों में किए गए पाप भी नष्ट हो जाते हैं। महादेव के द्वारा कही गई यह स्तुति बड़ी दिव्य है। जो मनुष्य प्रयत्न पूर्वक इस स्तुति का नित्य पाठ करता है, वह अमृत तत्व अर्थात परम वैष्णव पद को प्राप्त कर लेता है। हजारों अश्वमेघ और सैकड़ों वाजपेयी यज्ञों का अनुष्ठान करने से मनुष्य को जो फल प्राप्त होता है, वह फल एक बार इस कुलामृत स्तोत्र का पाठ करने से ही प्राप्त हो जाता है। अतः हम सभी कुलामृत स्तोत्र का पाठ प्रारंभ करते हैं। ओम पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्त मजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन् विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सदा ध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृत स्तोत्रं संपूर्णः। ओम पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्त मजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सदा ध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृत स्तोत्रं संपूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्त मजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन् विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सदा ध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृत स्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्त मजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सदा ध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृत स्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्त मजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं। शुभमेकाक्षरं विष्णुं सदा ध्यायन्युमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्युमुच्यते। ब्रह्मादिदेव गन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धना मुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्युमुच्यते। इति श्री गरुड़े महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्युमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्युमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्युमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्युमुच्यते। ब्रह्मादिदेव गन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धना मुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्युमुच्यते। इति श्री गरुड़े महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्युमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्युमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्युमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्युमुच्यते। ब्रह्मादिदेव गन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धना मुक्ति मिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं। विश्वेश्वरमजं विष्णुं सन्दाध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्तिमिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्विमुच्यते। सर्वात्मकञ्च वैयावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्विमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्विमुच्यते। ब्रह्मादिदेवगन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनामुक्तिमिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्विमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्विमुच्यते। इति श्री गरुड़े महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्विमुच्यते। निर्विकल्पं निराभासं। निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्युमुच्यते। सर्वात्मकञ्च वै यावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्युमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्युमुच्यते। ब्रह्मादिदेव गन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनामुक्तिमिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्युमुच्यते। इति श्री गरुडे महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः। कुलामृत स्तोत्रम्। यस्तु विश्वमनाद्यन्तमजमात्मनि संस्थितं सर्वज्ञं चलं विष्णुं सदा ध्यायेत् समुच्यते। देवं गर्भोचितं विष्णुं सदा ध्यायन्विमुच्यते। अशरीरं विधातारं सर्वज्ञानमनोरतिम् अचलं सर्वगं विष्णुं सदा ध्यायन्युमुच्यते। निर्विकल्पं निराभासं निष्प्रपञ्चं निरामयं वासुदेवं गुरुं विष्णुं सदा ध्यायन्युमुच्यते। सर्वात्मकञ्च वै यावदात्मचैतन्यरूपकं शुभमेकाक्षरं विष्णुं सदा ध्यायन्युमुच्यते। वाक्यातीतं त्रिकालज्ञं विश्वेशं लोकसाक्षिणं सर्वस्मादुतं विष्णुं सदा ध्यायन्युमुच्यते। ब्रह्मादिदेव गन्धर्वे मुर्मुनिभिः सिद्धचारणे योगिभिः सेवितं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनामुक्तिमिच्छं लोको ह्यशेषतः स्तुत्वैवं वरदं विष्णुं सदा ध्यायन्युमुच्यते। संसारबन्धनाक्तोऽपि मुक्तिमिच्छन् समाहितः अनन्तम् अव्ययं देवं विष्णुं विश्वप्रतिष्ठितं विश्वेश्वरमजं विष्णुं सन्दाध्यायन्युमुच्यते। इति श्री गरुडे महापुराणे कुलामृतस्तोत्रं सम्पूर्णः। ॐ पितृभ्यो नमः।